महान् परिश्रमः अस्माकं प्राचार्य महोदयानां नीरज शर्मा महोदयानां तो यदि वयं यत्र शिक्षकाः स्मः तथा वयं प्रयासं कर्तुं शक्नुमः वा। एकः विषयः आगच्छति, विषयः यत् छात्राः न मिलन्ति एव, व्यवस्था नास्ति, अत्रापि व्यवस्था न आसीत् किन्तु छात्राः आगताः खलु। तो अस्माकमपि यदा प्रयासः भवति तो निश्चयेन छात्राणां संख्या अपि आगच्छति। ये अस्माकं क्षेत्रे ये प्रभावी जनाः सन्ति तैः सह यदि वयं सम्पर्कं साधयामः, संस्कृतस्य वैशिष्ट्यं तु निश्चयेन बहवः जानन्ति, सर्वे जानन्ति, किन्तु संस्कृतार्थं कार्यं कर्तुमपि इच्छन्ति, तेषाम् इच्छा अस्ति, किन्तु अस्माकं सम्पर्कस्य न्यूनता अस्ति। सम्पर्कं कुर्मः चेत् एतादृशः परिणामः भवतां पुरतः आगच्छति। संस्कृतविद्यालयेषु छात्राः सन्ति, अतः महाविद्यालयेषु अपि छात्राः आगच्छन्ति इति तु महत्त्वपूर्णं योगदानं भवन्तः एतस्य विषये जानन्ति एव। इदानीं किन्तु एकः अत्यन्तं महत्त्वपूर्णः विषयः अस्ति। प्राच्य संस्कृत विद्यालयाः ये सन्ति तत्र छात्राणां तु समस्या अस्ति एव, किन्तु ये आधुनिक विद्यालयाः सन्ति यत्र इदानीं नवम दशम एकादश द्वादश कक्षायां छात्राः पठनार्थम् आगच्छन्ति, शासकीय विद्यालयाः ये सन्ति तत्रापि कुठाराघातः संस्कृतस्योपरि प्रारम्भः अस्ति। अद्यारभ्य न, अपि तु 2018 आरभ्य सः कुठाराघातः प्रारम्भः। वदन्ति तु संस्कृतस्य वैशिष्ट्यं किं, संस्कृतं तु अस्माकं जीवनं, संस्कृतं विना वयं भारतस्य कल्पनां कर्तुं न शक्नुमः, किन्तु तद् भवतां कार्ये दृश्यते वा? कार्ये तु न दृश्यते। 18 आरभ्य वयं सर्वे प्रयत्नशीला स्मः यत् त्रिभाषा सूत्रम् अनिवार्यं भवतु। मध्यप्रदेशे शासकीय विद्यालयेषु त्रिभाषासु एका राजभाषा भवन्तः जानन्त्येव, हिंदी भाषा। आङ्ग्लभाषां त्यक्तुं न शक्नुवन्ति, यतः सा भाषा तु इदानीं कार्यालयेषु सर्वत्र दृश्यते एव, अतः तां भाषां तु त्यक्तुमेव जनाः न इच्छन्ति। तृतीया भाषा अस्माकम् उत्तरक्षेत्रे, अस्माकं क्षेत्रे हिंदी संस्कृत भाषा एव भवति। तो संस्कृतभाषायाः उपरि कुठाराघातः आगतः प्रशासनस्य मध्यप्रदेशे, न केवलं मध्यप्रदेशे अपि तु केन्द्रसर्कारस्य एव एषा नीतिः। ततः एव आगतं यत् भाषायाः स्थाने भवन्तः व्यावसायिकं विषयं पाठयन्तु इति। यतोहि 7 विषयाणां पाठनं करणीयं चेत् नीतेः निर्धारणं करणीयं भवति, नीतिनिर्धारणं करणीयं भविष्यति, किन्तु नीतेः निर्धारणम् इदानीम् 18 आरभ्य 25 आहत्य 8 वर्षाणि 7 वर्षाणि व्यतीतानि, किन्तु नीतेः निर्धारणं न जातं यत् सप्तमः विषयः व्यावसायिकः भवतु। भाषायाः स्थाने व्यावसायिकं किमर्थं पाठ्यते? यतोहि वयं भारतीयज्ञानपरम्परायाः विषये वदामः, तस्य विषये संस्कृतं विना भारतीयज्ञानपरम्परायाः चिन्तनं कर्तुं शक्नुमः वा? नैव शक्यते। अतः मध्यप्रदेश सर्वकारस्य ये प्रतिनिधयः सन्ति तत्र यदा अस्माकं संस्कृतविदुषां संस्कृतशिक्षकाणां मेलनं भवति तदा निश्चयेन एषः विषयः निश्चयेन तत्र वक्तव्यः। यदि विद्यालयेषु, शासकीय विद्यालयेषु संस्कृतभाषा एव न भवति, यतोहि इदानीम् अहं तस्य संख्यात्मकं वदन् अस्मि, लक्षाधिकाः छात्राः व्यावसायिकं पठन्तः सन्ति। कस्य स्थाने? संस्कृतभाषायाः स्थाने। ते लक्षाधिकाः छात्राः व्यावसायिकविषयं प्रति गताः। वयम् एतद् व्यावसायिक इत्यस्य विरोधं न कुर्मः। अस्माकं विद्यालये 300 छात्राः सन्ति। 300 छात्रेषु
व्यावसायिक ये शिक्षकाः सन्ति, व्यावसायिक इत्यस्य नीतिनिर्धारकाः ये सन्ति, ते वदन्ति अस्माकं कृते 40 छात्राः तु अपेक्षिताः एव। भवन्तः 40 किमर्थम् इच्छन्ति? 300 ये छात्राः सन्ति सर्वान् व्यावसायिकान् पाठयन्तु, व्यावसायिकविषयान् पाठयन्तु। किमर्थं 40? सप्तमः विषयरूपेण पाठयन्ति चेत् 300 छात्राः सन्ति, तान् सर्वान् भवन्तः योग्यान् कर्तुं शक्नुवन्ति। ब्यूटी पाठयन्तु, IT पाठयन्तु, बैंकिंग पाठयन्तु, अस्माकं विरोधः नास्ति। संस्कृतस्य कृते अनुरोधः अस्ति, संस्कृतं मा समापयन्तु। किन्तु 18 आरभ्य वयं वदन्तः स्मः, एतस्य कृते सङ्घटनस्य अपि महान् परिश्रमः। तस्य विषये किञ्चित् वदामि चेत् हरियाणा राज्ये 7म विषयरूपेण व्यावसायिकविषयस्य स्थापना जाता। देहल्यां 7म विषयरूपेण व्यावसायिकः भविष्यति। राजस्थाने भवन्तः इदानीमेव श्रुतवन्तः, प्रथमकक्षा आरभ्य संस्कृतभाषा भविष्यति। मध्यप्रदेशे निवेदनं कुर्मः, आश्वासनं मिलति, किन्तु फलं न आगच्छति। अतः अहं राष्ट्रीय शिक्षा नीति 2020 तत्रत्यापि सदस्यः अस्मि। भाषा विषये, संस्कृत विषये विषयान् तत्र उपस्थापयामि। अस्माकं विगतमासे संगोष्ठी आसीत्, तत्र एषः विषयः कठोरतया कृतः यत् अग्रिमा या गोष्ठी भवति तत्र निश्चयेन संस्कृतस्य स्थानं भवतु। राष्ट्रीय शिक्षा नीति विषये तु संस्कृतस्य बहु उक्तं। तत्र प्रथमकक्षा आरभ्य संस्कृतभाषा भविष्यति, संस्कृतमाध्यमेन ये पाठयन्ति तादृश शिक्षकाणां नियुक्तिः भविष्यति। 6, 7, 8 अनन्तरं 9, 10, 11, 12 कक्षायामपि संस्कृतस्य स्थानं तत्र परिकल्पितम्, किन्तु कार्ये न दृश्यते। यतोहि कार्ये के संलग्नाः सन्ति, ये प्रशासनिकाः अधिकारिणः भवन्ति, तेषां रुचिः संस्कृतविषये विशिष्टतया एव अस्ति। किमर्थं संस्कृतमिति वदन्ति? का आवश्यकता संस्कृतस्य? किमर्थं संस्कृतं पाठयामः इति चेत्, संस्कृतं विना, संस्कृतमेव यदि भवन्तः निष्कासयन्ति चेत् संस्कारान् कुतः आगमिष्यन्ति, संस्काराः कुतः आगमिष्यन्ति? अतः संस्कारम् इच्छन्ति चेत् संस्कृतस्य महती आवश्यकता अस्मिन् समये दृश्यते। तो मित्राणि, त्रिभाषा सूत्रविषये यथा विषयः चलति स्म, त्रिभाषा सूत्रविषये वयं कठोरतया तत्र विषयान् स्थापितवन्तः यत् अग्रिमा गोष्ठी या भवति राष्ट्रियशिक्षानीतेः, तत्र निश्चयेन संस्कृतम् अनिवार्यं भवतु, 7मविषयरूपेण व्यावसायिकविषयः भवतु इत्यस्य विषये तत्र वयं स्थापनां कृतवन्तः, उक्तवन्तः। शिक्षामन्त्री महोदयानामपि आश्वासनम् अस्माकं कृते प्राप्तं। तेपि उक्तवन्तः, माध्यमिकशिक्षामण्डलस्य अध्यक्षा तत्र उपस्थिता आसीत्, एतस्य विषये नीतिनिर्धारणं कृत्वा 5-10 दिवसेषु सूचयतु इत्यपि उक्तवान्, किन्तु इदानीं पर्यन्तं न आगतम्। अस्माकं सर्वेषां पुरतः एषा वार्ता आगता, किन्तु यदि अग्रिमा गोष्ठी भवति तत्र पुनः विरोधः भविष्यति एव। भवन्तः दृष्टवन्तः, सङ्घटन प्रत्यक्षरूपेण आगतः, यतोहि बहवः लाञ्छन् आगच्छन्ति यत् सङ्घटनं विरोधं न करोति एतेषां, किमर्थमिति। सङ्घटनं सर्वकारस्य नास्ति, संस्कृतस्य अस्ति। संस्कृतस्य यत्र हानिः भविष्यति तत्र निश्चयेन संस्कृतभारती सङ्घटनं भवतां सर्वैः सह निश्चयेन तत्र भवतां पुरतः, भवतां सर्वैः सह तत्र विरोधं करिष्यत्येव। अतः भवन्तः सर्वे एनं विषयं निश्चयेन सर्वत्र यत्र गच्छन्ति, ज्येष्ठैः सह मिलन्ति, सर्वत्र चर्चायाः एषः विषयः। त्रिभाषा सूत्रम् अनिवार्यं भवतु, संस्कृतम् अनिवार्यं भवतु, वैकल्पिकं मा भवतु। राष्ट्रियशिक्षानीतिविषये किञ्चित् वदामि सामान्यरूपेण। तत्र भाषायाः यः विषयः आगतः यत् प्रारम्भ आरभ्य मातृभाषारूपेण अस्माभिः पाठनीयः अस्ति, किन्तु नीतिनिर्धारणविषये किम् एतदस्ति वा?
मातृभाषा अस्माकं भारते स्थितानां बालानां का भाषा? हिंदी भाषा वा? अत्र उत्तरक्षेत्रे मध्यक्षेत्रे तु हिंदी भाषा, दक्षिणभारतं गच्छामः तत्रत्य प्रान्तभाषाः याः सन्ति अस्माकं तमिळ् तेलुगु कन्नड इत्यादयः, मलयालम् इत्यादयः, ओडिसां प्रति गच्छामः ओडिया भाषा, असमीया भाषा। अतः मातृभाषया शिक्षणं भवतु इति शिक्षानीतिः कठोरतया वदति यत् मातृभाषया एव शिक्षणं प्रारम्भसमये भविष्यति। तर्हि आङ्ग्लभाषायाः स्थानं कुत्र भविष्यति? अतः ये नीतिनिर्धारकाः सन्ति ते तत्र आङ्ग्लभाषाम् अपि योजयन्तः सन्ति। तो सः एव खेदः अस्माकं कृते, यतोहि बालस्य यः विकासः भवति मातृभाषया उत्कृष्टतया तस्य विकासः भवति। यं विषयं सः मातृभाषया सम्यक्तया अवगच्छति सः विषयः आङ्ग्लभाषा माध्यमेन सः अवगन्तुं न पारयति। अतः प्रारम्भे तु मातृभाषया एव शिक्षणं भवतु इति राष्ट्रीयशिक्षानीतेः महत्वपूर्णम् एक अंशः अस्ति। संस्कृतभारती विषये भवन्तः जानन्त्येव, सङ्घटनमेकं संस्कृतकार्ये संस्कृतभाषायाः पुनरुज्जीवनाय सर्वदा संलग्नः अस्ति। बहवः कार्यकर्तारः संस्कृतभारती द्वारा 1 कोटि जनाः संस्कृत प्रशिक्षणं प्राप्तवन्तः। ते सर्वे संस्कृतेन सम्भाषणं कुर्वन्ति। एकदा संगठनस्य प्रमुखाः जनाः अस्माकं देशस्य प्रधानमन्त्री महोदयानां पुरतः गतवन्तः। तदा यत् वचनम् अस्माकं प्रधानमन्त्री महोदयानाम् आसीत् तत् किञ्चित् वदामि। संगठनस्य अस्माकं तस्मिन् समये अखिल भारतीय संगठनमन्त्रिणः मान्यः दिनेश कामत महोदयः अधुनैव अन्नपूर्णा पुरस्कार प्राप्तवन्तः काशी द्वारा। ते यदा अस्माकं प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयानां पुरतः गतवन्तः तदा नरेन्द्र मोदी महोदयः उक्तवन्तः, अहं पश्यन्नस्मि संस्कृतभारती बहु सम्यक् कार्यं कुर्वती अस्ति, सम्यक् जनान् पाठयन्ती अस्ति, किन्तु किञ्चित् परिवर्तनम् अपेक्षितम् इतोपि। तर्हि किम् इति? तर्हि उक्तवान् सः महोदयः उक्तवान् यत् संस्कृतभाषायां ये सुभाषिताः सन्ति, यदि भवन्तः बालानां कृते सुभाषितस्य महत्त्वं, सुभाषितानां स्मरणं, यदि ते सुभाषितान् स्मरन्ति ते चेत् निश्चयेन तेषां विकासः भविष्यति। भवन्तः जानन्ति अस्माकम् अत्र बहवः शिक्षकाः अत्र समुपस्थिताः, ते 9-10 कक्षायां सुभाषितान् पाठयन्तः सन्ति। वृत्तं यत्नेन संरक्षेत वित्तमेति च याति च, क्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः। श्रूयतां धर्म सर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अर्थात् भवन्तः सुभाषित संग्रहं कृत्वा छात्राणां कृते पाठयन्ति चेत् महान् लाभः भविष्यति इत्येकम् अंशं सः उक्तवान्। तृतीयं, संस्कृतपुस्तकेषु सर्वदा एतदेव दृश्यते यत् कश्चन एकः ऋषिः एकं वृक्षं तस्य अधः उपविश्य ऋषिः छात्रान् 5-6 छात्रान् उपाविश्य पाठयन् अस्ति। तद् मास्तु, तत् एकः विषयः अस्ति। किन्तु संस्कृतछात्रस्य हस्ते कंप्यूटर किमर्थं न भवेत्? सः कंप्यूटर शिक्षणं किमर्थं न जानीयात्? तथा चित्रं भवतां मनसि किमर्थं न आगच्छति? अतः संस्कृतस्य आधुनिकमपि अस्मिन् समये अपेक्षितं, तदा एव संस्कृतस्य विकासः निश्चयेन भविष्यति। अस्माकं बहव्यः योजनाः चलन्ति, कालिदास समारोहः भवति, भवन्तः जानन्ति। किन्तु कालिदास समारोहस्य पत्रं यदा आगच्छति तदा किं सर्वेषां विद्यालयानां कृते भवति उत केवल संस्कृतविद्यालयानां कृते भवति चेत् तत्र उल्लेखः भवति सर्वेषां विद्यालयानां कृते तत्र कालिदास समारोहः करणीयः अस्ति, प्रतियोगिताः कारणीयाः अस्ति। किन्तु के सक्रियाः भवन्ति? तस्य पृष्ठे के जनाः सन्ति? निष्क्रियता भवति। अतः एतादृशाः कार्यक्रमाः अपि निष्क्रियाः भवन्ति। अतः सक्रियतायाः आवश्यकता। यथा सक्रियता अद्य दृष्टा अत्र दृष्टा, तथा सक्रियता अस्माकं सर्वेषां शिक्षकाणां
हृदये यदि भवति कार्ये यदि भवति चेत् तत् कार्यमपि तत् फलमपि निश्चयेन अस्माकं सर्वेषां कृते मिलति एव। अहं वारं वारं धन्यवादान् व्याहरामि अस्माकं नीरज शर्मा महोदयाः उत्तमः कार्यक्रमस्य एका परिकल्पना कृता। अस्य महाविद्यालयस्य एतेन महाविद्यालयेन निश्चयेन अत्रत्य जनानां छात्राणां निश्चयेन विकासः भविष्यति इत्युक्त्वा एव अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्।